श्रीगुरुभ्यो नमः। ॐ नमो नारायणाय। नारायणीयम् अथ एकपञ्चाशत्तमं दशकम्। कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिः प्रगीतराम् समावृतो बहुतरवत्समण्डलैः सतीमनैर्निरगमदीशजीमनैः स्तव विनिर्यतस्तव चरणाम्भुजद्वयाद् ऊदञ्चिरं त्रिभुवनपावनं व्रजः महर्षयः पुलकधरैः कलेभरैः उदूहिरे धृतभवधीक्षणोत्सवाः प्रचारयत्यविरलशाद्वलेतले पश्योन्विभो भवति समं कुमारकैः अघासुरोऽन्यरुणदघाय वर्तनी भयानकः सपदि शयानकाकृतिः महाचलप्रतिमतनोर्गुहानिभा प्रसारितप्रथितमुखस्य कानने मुखोदरं विहरणकौतुकाद्गताः कुमारकाः किमपि विधूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरं क्वथत्तनौ पशुपकुले सवात्सखे विदन्निदन् त्वमपि विवेशितः प्रभो सुहृज्जनं विशरणमाशु रक्षितुम् गलोदरे विपुलितवर्ष्मणा त्वया महोरगेल्लुरतिनिरुद्धमारुते धृतं भवान् विदलितकण्ठमण्डलः विमोचयन् पशुपशून् विनिर्ययौ क्षणं दिविद्वदुपगमार्थमास्थितं महासुरप्रभवमहो महो महन् विनिर्गते त्वयि तु निलीनमञ्जसा सभस्थलेन नृतुरथो जगुः सुराः सविस्मयैः कमलभवादिभिः सुरैः अनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषे स्वकैर्भवानतनुत भोजनोत्सवम् विषाणिकामपि मुरलीनितम्भके निवेशयन् कफलधरः कराम्भुजे प्रहासयन् कलवचनैः कुमारकान् भुभोजितत्रिदशनगैर्मुदानुतः सुखासनं त्विह तव गोपमण्डले मुखासनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरै जगत्पते मरुत्पुरीनिलय गदा प्रपाहि माम्। इति श्रीमन्नारायणीये अघासुरवधं नाम एकपञ्चाशत्तमं दशकं समाप्तम्। नारायणखिलगुरो भगवन्नमस्ते। गुरुभ्यो नमः।